या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुदारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै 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 नमो नमः नमस्तस्यै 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 नमो नमः अष्टादशपीठमुलप्रार्थना ॐ लङ्कायां शाङ्करी देवी कामाक्षी काञ्चिकापुरी प्रद्युम्ले देवी चामुण्डे क्रौञ्चपट्टणे अलम्पुरी जोगुलाम्बा श्रीशैले भ्रमराम्बिका कोल्हापुरी महालक्ष्मी माहुर्ये ये कवीरिका उज्जयिन्यां महाकाळी पीठिकायां पुरहूतिका वोड्यायां गिरिजा देवी माणिक्या दक्षवाटिका हरिक्षेत्रे कामरूपी प्रयागे माधवेश्वरी ज्वालायां वैष्णवी देवी गया माङ्गल्यगौरिका वाराणां विशालाक्षी काश्मीरे तु सरस्वती अष्टादशपीठानि योगिनामपि दुर्लभम् सायङ्कालं पठेन्नित्यं सर्वरोगहरं दिव्यम् सर्वसंपत्करं शुभम् अष्टादशशक्तिपीठमु्यानमु श्री शाङ्करीदेवी श्रीसती शाङ्करीदेवी त्रिङ्कोमली पुरस्थिता उत्तमाङ्गप्रभागौरी भक्तकामफलप्रदा श्रीकामाक्षीदेवी काञ्चीपुराश्रिते देवी कामाक्षी सर्वमङ्गला चिन्ता तन्मात्रसन्तुष्टा श्री धलप्रदा श्रीशृङ्खलादेवी प्रजुम्ने वङ्गराज्ञायां शृङ्खला नामभूषिते विश्वमोहिते देवी शृङ्खला बन्धनासिनी श्रीचामुण्डेश्वरीदेवी क्रौञ्चपुरी स्थिता मता चामुण्डा दुष्टनाशिनी सर्वसिद्धिप्रदे भक्तपालनादीक्षिता श्रीजोगुलाम्बा देवी श्री जोगुलाम्बा जो महादेवी रौद्रवीक्षणलोचना अलं पुरी स्थिता माता सर्वार्धफलसिद्धिदा श्रीभ्रमराम्बिका देवी शिवपार्श्वस्थिता माता श्रीशैले शुभपीटिके भ्रमराम्बा महादेवी णा रसविक्षण श्रीभ्रमराम्बा देवी भ्रमराम्बा महादेवी करुणारसवीक्षण महालक्ष्म्याभिदा देवी करवीरा पुरस्थिता श्रीया कबीरादेवी पुरुषार्धप्रदा माता सम्पूर्णामृतवर्षिणी ये कबीरा महाशक्ति महुग्रामगुहास्थिता श्रीमहाकालीदेवी भवानी वीरविख्यात महाकाली महाकालेश्वरेश्वरी महाकाळी महाकाळेश्वरेश्वरी देवी क्षिप्रातिरस्थिता माता वाञ्छिताद्धप्रदायिनी पुरहूति सती माता पीटिका पुरसंस्थिता श्रीगिरिजादेवी पुत्रवत्पालिता देवी भक्तानुग्रहदायिनी ोड्रदेशे भुवनेशी गिरिजा नाम संस्थिता श्रीमाणिक्याम्बादेवी पालिकाखिललोकानां पल्लवारुणपाणिना दक्षवाटी स्थिता शक्तिः विख्याता माणिक्याम्बिका श्रीकामरूपिणी देवी कामरूपिणी विख्याता हरिक्षेत्रे सनातनी यो निमुद्रात्रिखण्डेशी मासे मासे निदर्शिता श्रीमाधवेश्वरी देवी माधवेश्वरी माङ्गल्यप्रयागस्थलवासिनी त्रिवेणी तीरे भुक्तिमुक्तिप्रदायिनी श्रीवैष्णवीदेवी तु हिनादृष्ठिता माता ज्वालामुखीति विश्रुता ज्वाला माला प्रभादेवी ज्ञानवैराग्यवर्धिनी श्रीमाङ्गल्यगौरीदेवी சர்வமங்கள கயா கௌரிகா அர்த்ததா மமாரி அோட்சதாாவி அக்யஃபலி ஸ்ரீ தேவி விஷாலாட்சிவிஷாலட்சி தேவி विख्यातवारणास्यां शिवान्तिके निरतान्नप्रदात्री च निर्भाग्यजनतोषिणी श्रीसरस्वतीदेवी ज्ञानप्रदा सती माता काश्मीरे तु सरस्वती महाविद्या महामाया ുക്തി മുക്തി പ്രദാ നവതുർ शैलपुत्री वन्दे वन्देवाञ्चितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम् ब्रह्मचारिणी दधानाकरपद्माभ्याम् अक्षमालाकमण्डलः देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा चन्द्रघण्टा पिण्डजप्रवरारूढा चण्डकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता कूष्माण्डदेवी सुरासं पूर्णकलशं रुधाराप्लुतमेव च धनाहस्तपद्माभ्यं कूष्माण्डा सुभदास्तु मे स्कन्दमाता सिंहासनगता नित्यं पद्माश्रितकरद्वया सुभगास्तु सदा देवी स्कन्दमाता यशस्विनी काच्यायनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी शुभं दद्या देवी दानवघातिनी कालरात्र एकवेणी जपा कर्णपुरानघ्नकरस्थिता कन्निका कर्णी तैलाव्यक्तशरीरिणी वामपादोल्लसल्लोहलता कण्टकभूषण वरमुद्ध ध्वजा कृष्ण करी। महागौरी श्वेतवृषे समारूढा श्वेताम्बरधरा शुचिः महागौरीशुभं दद्यात् महादेवप्रमोददा सिद्धदात्री सिद्धगन्धर्वयक्षायैः असुरैरमरैरपि सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदायिनी ಸರ್ವಂಗಳ ಮಾಂಗಲ್ ಶಿ ಸರ್ವಾರ್ಧಸಿ ಶರಣ್ಯೇತ್ರವಕೇ ದೇವ ನಾರಾಯಣೀ ನಮಸ್ತು ತೇ